ॐ देवी कुष्माण्डायै नमः। सुरासम्पूर्णकलशं रुधिरात्पलुतमेव च दधाना हस्तपद्माभ्यां कुष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कुष्माण्डा रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कुष्माण्डा यशस्वनीं भास्वर भानुनिभाम् अनाहत स्थितां चतुर्थ दुर्गा त्रिनेत्रां कमण्डलु चाप बाण पद्म सुधाकलश चक्र गदा जप वटीधरां पाटम्बर परिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहार केयूर किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां चारु चिबुकां कान्तकपोलां तुगं कुचां कोमलाङ्गी स्मेर्मुखी श्रीकण्ठी निम्ननाभिनितम्बनीं दुर्गतिनाशनी त्वं हि दरिद्रादिविनाशनीं। जयदां धनदा कुष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी कुष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारणीं परमानन्दमयी कुष्माण्डे प्रणमाम्यहम्। हंसरे मे शिर पातु कुष्माण्डे भवनाशिनीं हलस्करीं नेत्रे च हसरोश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिषु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिरात्पलुतमेव च दधाना हस्तपद्माभ्यां कुष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कुष्माण्डा रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कुष्माण्डा यशस्वनीं भास्वर भानुनिभाम् अनाहत स्थितां चतुर्थ दुर्गा त्रिनेत्रां कमण्डलु चाप बाण पद्म सुधाकलश चक्र गदा जप वटीधरां पाटम्बर परिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहार केयूर किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां चारु चिबुकां कान्तकपोलां तुगं कुचां कोमलाङ्गी स्मेर्मुखी श्रीकण्ठी निम्ननाभिनितम्बनीं दुर्गतिनाशनी त्वं हि दरिद्रादिविनाशनीं। जयदां धनदा कुष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी कुष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारणीं परमानन्दमयी कुष्माण्डे प्रणमाम्यहम्। हंसरे मे शिर पातु कुष्माण्डे भवनाशिनीं हलस्करीं नेत्रे च हसरोश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिषु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिरात्पलुतमेव च दधाना हस्तपद्माभ्यां कुष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कुष्माण्डा रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कुष्माण्डा यशस्वनीं भास्वर भानुनिभाम् अनाहत स्थितां चतुर्थ दुर्गा त्रिनेत्रां कमण्डलु चाप बाण पद्म सुधाकलश चक्र गदा जप वटीधरां पाटम्बर परिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहार केयूर किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां चारु चिबुकां कान्तकपोलां तुगं कुचां कोमलाङ्गी स्मेर्मुखी श्रीकण्ठी निम्ननाभिनितम्बनीं दुर्गतिनाशनी त्वं हि दरिद्रादिविनाशनीं। जयदां धनदा कुष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी कुष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारणीं परमानन्दमयी कुष्माण्डे प्रणमाम्यहम्। हंसरे मे शिर पातु कुष्माण्डे भवनाशिनीं हलस्करीं नेत्रे च हसरोश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिषु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरा सम्पूर्णकलशं रुधिरात् प्लुतमेव च दधाना हस्तपद्माभ्यां कुष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कुष्माण्डा रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कुष्माण्डा यशस्विनीं भास्वर भानुनिभाम् अनाहत स्थितां चतुर्थ दुर्गा त्रिनेत्रां कमण्डलु चाप बाण पद्म सुधाकलश चक्र गदा जप वटीधरां पाटम्बर परिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहार केयूर किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां चारु चिबुकां कान्तकपोलां तुगं कुचां कोमलाङ्गी स्मेरमुखी श्रीकण्ठी निम्ननाभिनितम्बनीं दुर्गतिनाशनी त्वं हि दरिद्रादिविनाशनीं जयदां धनदा कुष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी कुष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारणीं परमानन्दमयी कुष्माण्डे प्रणमाम्यहम्। हंसरे मे शिर पातु कुष्माण्डे भवनाशिनीं हलस्करीं नेत्रे च हसरोश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिषु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरा सम्पूर्णकलशं रुधिरात् प्लुतमेव च दधाना हस्तपद्माभ्यां कुष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कुष्माण्डा रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कुष्माण्डा यशस्विनीं भास्वर भानुनिभाम् अनाहत स्थितां चतुर्थ दुर्गा त्रिनेत्रां कमण्डलु चाप बाण पद्म सुधाकलश चक्र गदा जप वटीधरां पाटम्बर परिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहार केयूर किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां चारु चिबुकां कान्तकपोलां तुगं कुचां कोमलाङ्गी स्मेरमुखी श्रीकण्ठी निम्ननाभिनितम्बनीं दुर्गतिनाशनी त्वं हि दरिद्रादिविनाशनीं जयदां धनदा कुष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी कुष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारणीं परमानन्दमयी कुष्माण्डे प्रणमाम्यहम्। हंसरे मे शिर पातु कुष्माण्डे भवनाशिनीं हलस्करीं नेत्रे च हसरोश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिषु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरा सम्पूर्णकलशं रुधिरात् प्लुतमेव च दधाना हस्तपद्माभ्यां कुष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कुष्माण्डा रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा। कुष्माण्डा यशस्वनीं भास्वर भानुनिभाम् अनाहत स्थितां चतुर्थ दुर्गा त्रिनेत्रां कमण्डलु चाप बाण पद्म सुधाकलश चक्र गदा जप वटीधरां पाटंबर परिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहार केयूर किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां चारु चिबुकां कान्तकपोलां तुगं कुचां कोमलाङ्गी स्मेर्मुखी श्रीकण्ठी निम्ननाभिनितम्बनीं दुर्गतिनाशनी त्वं हि दरिद्रादिविनाशनीं। जयदां धनदा कुष्माण्डे प्रणमाम्यहं जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी कुष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारणीं परमानन्दमयी कुष्माण्डे प्रणमाम्यहं। हंसरे मे शिर पातु कुष्माण्डे भवनाशिनीं हलस्करीं नेत्रे च हसरोश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिग्विदिशु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरा सम्पूर्णकलशं रुधिरात् प्लुतमेव च दधाना हस्तपद्माभ्यां कुष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कुष्माण्डा रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कुष्माण्डा यशस्वनीं भास्वर भानुनिभाम् अनाहत स्थितां चतुर्थ दुर्गा त्रिनेत्रां कमण्डलु चाप बाण पद्म सुधाकलश चक्र गदा जप वटीधरां पाटंबर परिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहार केयूर किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां चारु चिबुकां कान्तकपोलां तुगं कुचां कोमलाङ्गी स्मेर्मुखी श्रीकण्ठी निम्ननाभिनितम्बनीं दुर्गतिनाशनी त्वं हि दरिद्रादिविनाशनीं। जयदां धनदा कुष्माण्डे प्रणमाम्यहं जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी कुष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारणीं परमानन्दमयी कुष्माण्डे प्रणमाम्यहं। हंसरे मे शिर पातु कुष्माण्डे भवनाशिनीं हलस्करीं नेत्रे च हसरोश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिग्विदिशु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरा सम्पूर्णकलशं रुधिरात् प्लुतमेव च दधाना हस्तपद्माभ्यां कुष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कुष्माण्डा रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कुष्माण्डा यशस्वनीं भास्वर भानुनिभाम् अनाहत स्थितां चतुर्थ दुर्गा त्रिनेत्रां कमण्डलु चाप बाण पद्म सुधाकलश चक्र गदा जप वटीधरां पाटंबर परिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहार केयूर किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां चारु चिबुकां कान्तकपोलां तुगं कुचां कोमलाङ्गी स्मेर्मुखी श्रीकण्ठी निम्ननाभिनितम्बनीं दुर्गतिनाशनी त्वं हि दरिद्रादिविनाशनीं। जयदां धनदा कुष्माण्डे प्रणमाम्यहं जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी कुष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारणीं परमानन्दमयी कुष्माण्डे प्रणमाम्यहं। हंसरे मे शिर पातु कुष्माण्डे भवनाशिनीं हलस्करीं नेत्रे च हसरोश्च ललाटकं। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिगविदिषु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरा सम्पूर्णकलशं रुधिरात् पलुतमेव च दधाना हस्तपद्माभ्यां कुष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कुष्माण्डा रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कुष्माण्डा यशस्वनीं भास्वर भानुनिभाम् अनाहत स्थितां चतुर्थ दुर्गा त्रिनेत्रां कमण्डलु चाप बाण पद्म सुधाकलश चक्र गदा जप वटीधरां पाटम्बर परिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहार केयूर किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां चारु चिबुकां कान्तकपोलां तुगं कुचां कोमलाङ्गी स्मेरमुखी श्रीकण्ठी निम्ननाभिनितम्बनीं दुर्गतिनाशनी त्वं हि दरिद्रादिविनाशनीं। जयदां धनदा कुष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी कुष्माण्डे प्रणमाम्यहं। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारणीं परमानन्दमयी कुष्माण्डे प्रणमाम्यहं। हंसरे मे शिर पातु कुष्माण्डे भवनाशिनीं हलस्करीं नेत्रे च हसरोश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिगविदिषु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरा सम्पूर्णकलशं रुधिरात् पलुतमेव च दधाना हस्तपद्माभ्यां कुष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कुष्माण्डा रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कुष्माण्डा यशस्वनीं भास्वर भानुनिभाम् अनाहत स्थितां चतुर्थ दुर्गा त्रिनेत्रां कमण्डलु चाप बाण पद्म सुधाकलश चक्र गदा जप वटीधरां पाटम्बर परिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहार केयूर किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां चारु चिबुकां कान्तकपोलां तुगं कुचां कोमलाङ्गी स्मेरमुखी श्रीकण्ठी निम्ननाभिनितम्बनीं दुर्गतिनाशनी त्वं हि दरिद्रादिविनाशनीं। जयदां धनदा कुष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी कुष्माण्डे प्रणमाम्यहं। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारणीं परमानन्दमयी कुष्माण्डे प्रणमाम्यहं। हंसरे मे शिर पातु कुष्माण्डे भवनाशिनीं हलस्करीं नेत्रे च हसरोश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिगविदिषु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरा सम्पूर्णकलशं रुधिरात् पलुतमेव च दधाना हस्तपद्माभ्यां कुष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कुष्माण्डा रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कुष्माण्डा यशस्वनीं भास्वर भानुनिभाम् अनाहत स्थितां चतुर्थ दुर्गा त्रिनेत्रां कमण्डलु चाप बाण पद्म सुधाकलश चक्र गदा जप वटीधरां पाटम्बर परिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहार केयूर किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां चारु चिबुकां कान्तकपोलां तुगं कुचां। कोमलांगी स्मेरमुखी श्रीकंठी निम्ननाभिनितम्बनीं दुर्गतिनाशनी त्वं हि दरिद्रादि विनाशनीं। जय दाम धनदा कुष्मांडे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधार रूपिणीं चराचरेश्वरी कुष्मांडे प्रणमाम्यहम्। त्रैलोक्य सुंदरी त्वं हि दुःख शोक निवारणीं परमानंदमयी कुष्मांडे प्रणमाम्यहम्। हंसरे में सिर पातु कुष्मांडे भवनाशिनीं हलस्करीं नेत्रे च हसरोश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इंद्राणी दक्षिणे मम। दिग्विदिषु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरा सम्पूर्ण कलशं रुधिरात् प्लुतमेव च दधाना हस्तपद्माभ्यां कुष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कुष्माण्डा रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कुष्माण्डा यशस्वनीं भास्वर भानुनिभाम् अनाहत स्थितां चतुर्थ दुर्गा त्रिनेत्रां कमण्डलु चाप बाण पद्म सुधा कलश चक्र गदा जप वटीधरां पाटंबर परिधानां कमनीयां मृदु हास्या नानालङ्कार भूषितां मंजीर हार केयूर किङ्किणी रत्न कुण्डल मण्डितां प्रफुल्ल वन्दनां चारु चिबुकां कान्त कपोलां तुगं कुचां कोमलांगी स्मेरमुखी श्रीकंठी निम्ननाभिनितम्बनीं दुर्गतिनाशनी त्वं हि दरिद्रादि विनाशनीं। जय दाम धनदा कुष्मांडे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधार रूपिणीं चराचरेश्वरी कुष्मांडे प्रणमाम्यहम्। त्रैलोक्य सुंदरी त्वं हि दुःख शोक निवारणीं परमानंदमयी कुष्मांडे प्रणमाम्यहम्। हंसरे में सिर पातु कुष्मांडे भवनाशिनीं हलस्करीं नेत्रे च हसरोश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इंद्राणी दक्षिणे मम। दिग्विदिषु सर्वत्रैव कुम्बीजं सर्वदावतु। देवी कुष्माण्डायै नमः। ॐ दुर्गा देव्यै नमः।